ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नूतनजलधररुचये गोपवधूलीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीनभस्य बीजाय चूडामणि कृतविधर्बलजी कृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। चिकीर्षा कृतिसाध्येष्टसाधनत्वमतिस्तथा उपादानस्य साध्यक्षं प्रवृत्तौ जनकं भवेत्। तर्हि चिकीर्षा कृतिसाध्य इष्टसाधनत्वमतिस्तथा उपादानस्य च अध्यक्षं प्रवृत्तौ जनकं भवेत्। तर्हि कृतिसाध्य इष्टसाधनत्वमतिः चिकीर्षा उपादानस्य अध्यक्षञ्च प्रवृत्तौ जनकं भवेत् इति। नाम कृतिसाध्येष्टसाधनत्वज्ञानं चिकीर्षा एवमेव उपादानस्य प्रत्यक्षं नाम किम् उपादानं नाम किं समवायिकारणस्य प्रत्यक्षम् अपि तत्र प्रवृत्तौ कारणं भवेत्। नाम जानाति इच्छति यतते ततः इच्छति यतते इति खलु उच्यते। यतते तत्र यतते इत्यनेन प्रवृत्तिरुच्यते। तर्हि सा प्रवृत्तिः कथं भवति? इष्टसाधनत्वज्ञानं विना न भवति। तदपि इष्टसाधनत्वं कृतिसाध्येष्टसाधनत्वज्ञानं केवल इष्टसाधनत्वम् इति वक्तुं नैव शक्यते। तदुत्तरं चिकीर्षा जायते, तदुत्तरं प्रवृत्तिः। एवं किञ्चित् तत्र उपादानस्य ज्ञानं विना नाम इदानीं घटस्य निर्माणं कथं कर्तव्यम् इति अज्ञात्वा अस्माकं कृतिसाध्यत्वम् इष्टसाधनत्वज्ञानम् अस्ति चेदपि तत्र प्रवृत्तिर्न जायते। घटस्य निर्माणं कथं कर्तव्यम् इति ज्ञातव्यं खलु। तज्ज्ञानेन विना नैव भवति। अतः तदपि ज्ञानं तत्र अपेक्षते इति उच्यते। तर्हि मधुविषसम्पृक्त अन्नभोजनादौ बलवदनिष्ट अनुबन्धित्वेन चिकीर्षाभावात् न प्रवृत्तिरिति भावः। तर्हि तत्र मधुविषसम्पृक्त अन्नभोजने कृतिसाध्यत्वमस्ति, इष्टसाधनत्वमपि अस्ति। मधुसम्पृक्तत्वात् कृतिसाध्यत्वम् इष्टसाधनत्वमस्ति। एवं अन्नम् इति कृत्वा अन्नस्य भोजनं तु कृतिसाध्यमेव इति कृत्वा द्वयमप्यस्ति इत्यतः तत्र कुतः न चिकीर्षा न वा प्रवृत्तिः कुतो न जायते इति चेत् तत्र बलवदनिष्ट अनुबन्धित्वम् अस्ति। बलवदनिष्टं किं? मरणं। बलवत् अनिष्टं मरणं। तर्हि मरणस्य अनुबन्धी एव इदं कारणमेव भवति इत्यतः अस्य ज्ञानेन न तत्र चिकीर्षा। यदा विषसम्पृक्तत्वं ज्ञायते अन्ने अतः तद्भोजने न उभयसत्त्वेपि कृतिसाधनं प्रतिबन्धकज्ञानम् अस्ति इत्यभिप्रायः। तर्हि तत्र इत्यतः किं क्रियते इत्युक्तौ प्रतिबन्धकत्वम् इत्यपेक्षया बलवदनिष्ट अननुबन्धित्वम् अपि तत्र कारणम्। अननुबन्धित्वज्ञानमपि कारणम्। यथा कृतिसाध्येष्टसाधनत्वज्ञानं तद्वद् बलवदनिष्ट अननुबन्धित्वज्ञानमपि स्वातन्त्र्येण कारणम् इति उच्यते। कृतिसाध्य इष्टसाधनता ज्ञानादिवत् नाम ज्ञानम् इव बलवदनिष्ट अननुबन्धित्वज्ञानमपि स्वातन्त्र्यान्वयव्यतिरेकाभ्यां प्रवृत्तौ कारणमित्यपि वदन्ति। नाम कृतिसाध्येष्टसाधनत्वज्ञानमस्ति चेदपि बलवदनिष्ट अनुबन्धित्वम् अथवा बलवदनिष्ट अननुबन्धित्वज्ञानं नास्ति चेत् बलवदनिष्ट अननुबन्धित्वं नाम इदं मरणस्य साधनं न इति ज्ञानं नास्ति चेत् प्रवृत्तिर्नैव जायते। अतः यथा कृतिसाध्येष्टसाधनत्वज्ञानं पृथक् स्वातन्त्र्येण यथा वा प्रवृत्तौ कारणं तद्वत् बलवदनिष्ट अननुबन्धित्वज्ञानमपि कारणं स्वातन्त्र्येण कारणम् अन्वयव्यतिरेकाभ्याम्। यथा वा प्रवृत्तौ सत्यां कृतिसाध्येष्टसाधनता ज्ञानम् अपेक्षते अस्ति चेदेव नाम तत्र तयोः कार्यकारणभावः एवम् एतादृशस्य कृतिसाध्येष्टसाधनता ज्ञानस्य अभावे च प्रवृत्तिर्न जायते। तद्वदेव बलवदनिष्ट अननुबन्धित्वज्ञानम् अवश्यं तत्र कारणं भवति अन्वयव्यतिरेकसहचारज्ञानसत्त्वात् इति केचन वदन्ति इति। कार्यताज्ञानं प्रवर्तकमिति गुरवः। इदानीम् अत्र मीमांसकाः नाम प्राभाकराः गुरवः इति
तर्हि ते किं वदन्ति केवलं कार्यताज्ञानमेव प्रवर्तकं प्रवृत्तिजनकं कार्यत्वं नाम कृतिसाध्यत्वं तथा हि ज्ञानस्य प्रवृत्तौ जननीयायां नाम ज्ञानेन प्रवृत्तौ जननीयायां चिकीर्षा अतिरिक्तं नापेक्षितमस्ति नाम ज्ञानेन प्रवृत्तिः यदि नाम जननीया नाम उत्पादनीया चेत् तत्र चिकीर्षा एव अपेक्षते चिकीर्षा नाम का कर्तुमिच्छा कर्तुमिच्छा नाम कृतिसाध्यत्व प्रकारिका इच्छा कार्यत्व प्रकारिका इच्छा इत्युच्यते सा च कृतिसाध्यता ज्ञानसाध्या सा च नाम सा चिकीर्षा कृतिसाध्यता ज्ञानसाध्या तत्र इष्टसाधनत्वं नापेक्षते चिकीर्षायाः उत्पत्तौ कृतिसाध्यता ज्ञानमस्ति चेदलं स्वप्रकार प्रकारक धीसाध्यत्व नियमात् इच्छायाः स्वप्रकार प्रकारक धीसाध्यत्व नियमात् नाम इच्छा केन जायते इति चेत् इच्छा स्वशब्देन स्वीकार्या इच्छा प्रकारः एव प्रकारः यस्यां धियां सा स्वप्रकार प्रकारक धीः नाम इच्छायां यः विषयः यः प्रकारः स एव प्रकारः यस्मिन् ज्ञाने विषयः प्रकारः तज्ज्ञानेनैव इयम् इच्छा जायते नाम इच्छायाः अयं नियमः ज्ञानेच्छयोः समानविषयकत्वम् अवश्यं तत्र अपेक्षते प्रकारत्वं समानप्रकारकत्वं तदेव उच्यते स्वप्रकार प्रकारकधीसाध्यत्वम् इति इच्छा प्रकारः एव प्रकारः यस्मिन् ज्ञाने यस्यां धीः सा धीः स्वप्रकार प्रकारक धीः तया धिया इदं साध्यते इच्छा साध्यते अतः कृति साध्य प्रकारकं यद् ज्ञानं कृति साध्यता यद् ज्ञानं तदेव चिकीर्षा नाम का चिकीर्षा हि कृति साध्यत्व प्रकारिका इच्छा तर्हि अस्याम् इच्छायां प्रकारः कः स्वं कृतिसाध्यत्व प्रकार चिकीर्षा चिकीर्षा निरूपित प्रकारताश्रयः कः स्वप्रकारः नाम चिकीर्षा निरूपित प्रकारताश्रयः विषयः कः कृतिसाध्यत्वं कृतिसाध्यत्वमेव प्रकारः यस्मिन् ज्ञाने तत् किं कार्यता ज्ञानं तर्हि चिकीर्षा हि कृतिसाध्यत्व प्रकारिका इच्छा तत्र कृतिसाध्यत्वं प्रकारः तत्प्रकारक ज्ञानं चिकीर्षायां तद्वारा च प्रवृत्तौ हेतुः नाम तद्वारा नाम चिकीर्षा द्वारा च प्रवृत्तौ हेतुः न तु इष्टसाधनता ज्ञानं तत्र हेतुः न तु इष्टसाधनता ज्ञानं तत्र हेतुः किमर्थम् इति चेत् यदि कृतिसाध्यत्वम् इति नियमेन न उच्यते तर्हि किं भवति केवलम् इष्टसाधनता ज्ञानं प्रवृत्तौ कारणमिति यद् उच्यते कृत्यसाध्येऽपि चन्द्रमण्डलानयनादौ प्रवृत्त्यापत्तेः चन्द्रमण्डल आनयनम् इष्टसाधनं चन्द्रमण्डलस्य आनयनं तर्हि चन्द्रमण्डलानयनं यद्यपि इष्टसाधनं तत्र कुतो न प्रवर्तते जनः इति चेत् तत् कृत्य असाध्यमित्यतः अतः कृतिसाध्यत्वं ज्ञानम् अवश्यं प्रवृत्तौ कारणमिति वक्तव्यं चिकीर्षाद्वारा ननु कृत्यसाध्यता ज्ञानं प्रतिबन्धकं नाम इष्टसाधनता ज्ञानं प्रवर्तकं किम् इष्टसाधनता ज्ञानं प्रवृत्तौ कारणं कृत्यसाध्यता ज्ञानं प्रतिबन्धकं तर्हि चन्द्रमण्डल आनयने कृत्यसाध्यत्वज्ञानमस्ति यद्यपि इष्टसाधनता ज्ञानम् अस्ति तथापि प्रतिबन्धकज्ञानसत्त्वात् न प्रवृत्तिः यत्र तु भोजनादौ तत्र कृत्यसाध्यत्वज्ञानं नास्ति इष्टसाधनता ज्ञानं च अस्ति इत्यतः तत्र प्रवृत्तिः प्रतिबन्धक अभावसहित कारणस्य सत्त्वात् तत्र कार्यम् उत्पद्यते प्रवृत्तिरूपम् इति चेन्न तदभावापेक्षया कृतिसाध्यता ज्ञानस्य लघुत्वात् नाम कृत्यसाध्यता ज्ञानस्य प्रतिबन्धकत्वं तदभावस्य प्रवृत्तौ प्रयोजकत्वम् अथवा कारणत्वम् इति अपेक्षया
नाम तदभावज्ञानं नाम क्षम्यताम् अत्र कथमस्ति कृत्यसाध्यताज्ञानं नाम किं कृत्यसाध्यत्वं नाम कृतिसाध्यत्व अभावः तर्हि कृतिसाध्यत्व अभावज्ञानस्य प्रतिबन्धकत्वम् इत्यपेक्षया कृतिसाध्यत्वप्रकारकज्ञानस्य कारणत्वम् इति लाघवमस्ति शरीरकृतं लाघवम् एकस्य तु प्रतिबन्धकत्वं त्वया कल्पनीयं खलु तदपेक्षया तत्र प्रतियोगिनः एव कारणत्वकल्पनेन एव उपपत्तौ तत्र लाघवात् कृतिसाध्यताज्ञानस्यैव लघुत्वात् तदेव कारणं भवतु न च द्वयोरपि हेतुत्वं भवतु कृतिसाध्यत्वज्ञानम् इष्टसाधनत्वज्ञानम् उभयमपि हेतुर्भवतु इति चेत् गौरवात् तत् नैव भवति एकेनैव कारणेन कार्योत्पत्ति संभवे द्वितीयस्य कारणत्वं वृथा किमर्थं कल्पनीयम् इति ननु त्वन्मतेपि त्वन्मते नाम प्राभाकराणां मते नाम येन कृतिसाध्यताज्ञानं केवलम् एकमेव प्रवृत्तौ कारणमित्युच्यते तस्मिन् मतेपि मधुविषसम्पृक्त अन्नभोजने चैत्यवन्दने च प्रवृत्त्यापत्तिः कार्यताज्ञानस्य सत्त्वात् अत्र कृतिसाध्यत्वम् अस्ति मधुविषसम्पृक्त अन्नभोजनं चैत्यवन्दनम् आस्तिकानां चैत्यवन्दनं तावत् पापजनकम् इदं तत्रापि आगतं कुत्र नीलकण्ठ्यां मङ्गलवादे आगतं शिष्टः इत्यत्र तत्र आगतमस्ति तर्हि तत्र मधुविषसम्पृक्तान्नभोजने चैत्यवन्दने अपि इदानीं कार्यताज्ञानस्य सत्त्वात् प्रवर्तकत्वं स्यात् इति चेन्न स्वविशेषणवत्ता प्रतिसन्धानजन्यकार्यताज्ञानस्य प्रवर्तकत्वात् कार्यताज्ञानं नाम केवलं कार्यताज्ञानं प्रवृत्तिजनकम् इति न किन्तु स्वविशेषणवत्ता प्रतिसन्धानजन्यं यत् कार्यत्वज्ञानम् इदानीं स्वविशेषणवत्ता प्रतिसन्धानं नाम किम् इति चेत् प्रतिसंधानं नाम ज्ञानं स्वशब्देन प्रवर्तकः पुरुषः स्वीकार्यः नाम यः प्रवर्तते सः पुरुषः स्वपदार्थः स्वविशेषणं नाम स्वस्मिन् विद्यमानं नाम स्व आत्मनि विद्यमानं किञ्चित् विशेषणं तत् कीदृशं विशेषणं स्यात् कामना स्यात् नाम सोमयागादौ प्रवृत्तौ तत्र स्वर्गे इच्छा कामना स्वविशेषणं स्वविशेषणवत्तमं तत्र किं यत्र प्रवर्तते तत्र स्यात् पाके वा भोजने वा स्वविशेषणम् इच्छायाः साधनत्वं स्वविशेषणवत्वं कुत्र ज्ञायेत पाकादौ तदेव स्वविशेषणवत्ता प्रतिसन्धानं ज्ञानं तेन ज्ञानेन तज्ज्ञानम् अनुमित्यात्मकम् अत्र अधः पश्यामश्चेत् भवति स्वं प्रवर्तमानः पुरुषः तद्विशेषणं काम्ये कामना काम्ये नाम किं काम्यप्रवृत्तौ कामना नित्यप्रवृत्तौ नाम नित्ये सन्ध्यावन्दनादौ तु कामना इति वक्तुं नैव शक्यते तत्र तु कालशौचादि नाम विहितकालशुचिजीवित्वं सन्ध्याकाले सन्ध्यावन्दनं कर्तव्यं तावदेव तत्र विहितकालशुचिजीवित्वमेव तत्र विशेषणं भवति तद्वत्ता नाम पक्षे सम्बन्धः सन्ध्यावन्दने वा भोजने वा सम्बन्धः तदेव ज्ञानं तस्य प्रतिसन्धानं ज्ञानं तस्य कार्यताज्ञान हेतुता कथं लिङ्गज्ञानविधया परामर्श रूपेण तथा हि कथं भवति पाकः मत्कृतिसाध्यः इत्यनुमितिः पाकः मत्कृतिसाध्यः मत्कृतिं विना असत्त्वे सति मदिष्टसाधनत्वात् इत्यनुमानम् तर्हि इष्टसाधनवत्ता ज्ञानात्मक परामर्शजन्य अनुमितिः एव तत्र कार्यताज्ञानम् इति जातम् तर्हि पाकः मत्कृतिसाध्यः इत्येव कार्यताज्ञानम् इदञ्च कार्यताज्ञानं मत्कृतिं विना सत्त्वे सति मदिष्टसाधनत्वादिति हेतुघटित नाम हेतुज्ञानेन तत्र तादृशज्ञानं जायते चेदेव तर्हि इदानीं किं जातं मधुविषसम्पृक्तान्नभोजने चैत्यवन्दने वा मदिष्टसाधनत्वं नास्ति किमर्थम् अनिष्टसाधनमेव तत् चैत्यवन्दनं पापकारणम् अनिष्टसाधनं तदेव तत्र उच्यते इति चेन्न स्वविशेषणवत्ता प्रतिसन्धानजन्यकार्यताज्ञानस्य प्रवर्तकत्वात् काम्ये यागपाकादौ कामना स्वविशेषणं ततश्च बलवदनिष्ट अननुबन्धि काम्यसाधनताज्ञानेन कार्यताज्ञानम् बलवदनिष्ट अननुबन्धि इदञ्च पाको वा भवतु यागो वा भवतु बलवद्यदनिष्टं नरकादिकं तस्य अननुबन्धि नाम तदजनकम् एवमेव
अननुबन्धि काम्य साधनता ज्ञानम् इष्ट साधनता ज्ञानं काम्यं नाम किम् इष्टम् इष्टं काम्यमिति द्वयमप्येकमेव इष्ट साधनत्वं साधनं च तदेव खलु उच्यते मत्कृतं विना अनुभवमानत्वे सति मदिष्ट साधनत्वात् इति ज्ञानेन कार्यता ज्ञानं जायते ततः प्रवृत्तिः अत एव तृप्तः कुतो न पुनः पुनर्भोजने न प्रवर्तते तृप्तश्च भोजने न प्रवर्तते किमर्थं तदानीं कामनायाः पुरुष विशेषणत्वाभावात् कामना नष्टा स्वविशेषणवत्वं नास्ति इदानीम् अतः स्वविशेषणवत्वाभावात् स्वविशेषणवत्ता प्रतिसन्धानजन्यकार्यत्वज्ञानं नास्ति केवलकार्यत्वज्ञानसत्तेऽपि यतः किं यथाशक्ति भोजनं क्रियते चेदपि कार्यकृतिसाध्यत्वं तु सर्वदा भोजने अस्ति एव तथापि न अस्माभिः भोजने पुनः न प्रवर्तामहे वयं नित्ये च शौचादिकं पुरुषविशेषणं तच्च शौचादिकं सन्ध्यावन्दनोत्तरम् अपगतं मम सा कामना शान्ता इदानीं सा इत्यतः तेन शौचादिज्ञानाधीनकृतिसाध्यताज्ञानात् तत्र प्रवृत्तिः तर्हि अत्रैव स्थापयामः इदं किञ्चित् शनैः पठामश्चेत् किञ्चित् सम्यक्